सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। सर्वेभ्यः नमो नमः। विषयः अस्ति रघुवंशम् इति महाकाव्यस्य परिचयः। आदौ काव्यं नाम किम् इति काव्यस्य सामान्यपरिचयः ज्ञातव्यः भवति। तर्हि कवेः कर्म काव्यम् इति विग्रहे कव्रिवर्णे इति धातोः ण्यत् प्रत्यये काव्यम् इति शब्दस्य निष्पत्तिः इति काव्यशब्दस्य निर्वचनं भवति। परन्तु काव्यस्य लक्षणं किं तदुच्यते शब्दार्थौ सहितौ काव्यम्। इदं प्रसिद्धं लक्षणमस्ति। शब्दार्थौ सहितौ काव्यं केन सहितौ तदुच्यते लोकोत्तरचमत्कारकारक रमणीयता धर्मेण गुणालङ्कारादीना रसादिव्यञ्जकत्वेन वा सहितौ शब्दार्थौ काव्यम् इत्यभिधीयते। एवञ्च काव्येषु अत्र शब्दार्थौ सहितौ इति उक्तं। तर्हि केन सहितौ तदुच्यते लोकोत्तरचमत्कारकारक रमणीयता धर्मेण गुणालङ्कारादीना रसादिव्यञ्जकत्वेन। तर्हि रसादिव्यञ्जकत्वेन वा सहितौ। तर्हि तत्र रसादिव्यञ्जकाः तत्र भवेयुः। पुनः तत्र करुण शृङ्गार वीर इत्यादि ये नवरसाः सन्ति तेषामत्र ग्रहणं। पुनः गुणालङ्कारादीना गुणत्रयमस्ति। ओजः प्रसादः माधुर्यम् इति गुणत्रयमस्ति। पुनः अलङ्कारादि अस्ति उपमालङ्कारः अनुप्रासादि अलङ्काराः सन्ति तैः सहितं। किञ्च तत् कीदृशं भवेत् लोकोत्तरचमत्कारकारकरमणीयताधर्मेण एतादृशं भवेत्। तत्र रमणीयता भवति कीदृशी रमणीयता लोकोत्तरचमत्कारकारकरमणीयता। तत् लोके तत् न लभ्यते। तत् लोकोत्तर अलोकसामान्यम् इति उच्यते तथा भवति। तादृशं गुणालङ्कारादीना रसादिव्यञ्जकत्वेन सहितौ शब्दार्थौ काव्यम् इति उच्यते। चमत्कारकारक नाम तत् चमत्कारं जनयति आनन्दं जनयति एवम्। एवं काव्येषु आदिकाव्यं भवति इदमस्ति मा निषाद प्रतिष्ठां त्वम् अगमः शाश्वती समाः यत् क्रौञ्चमिथुनाद् एकम् अवधिः काममोहितम् इति पद्यं तत् आदिकाव्यम् इति उच्यते। अयं रामायणे अयम् इदं पद्यं लभ्यते। तस्मात् वाल्मीकिः आदिकविः इति उच्यते। अग्रे गच्छामः। इदानीं काव्यस्य भेदाः। काव्यस्य आदौ द्विधा भेदः क्रियते दृश्यकाव्यं श्रव्यकाव्यं। दृश्यकाव्यम् इत्यस्य रूपकम् इति नामान्तरमस्ति। तत्र दशरूपकम् इति प्रसिद्धिः अस्ति। अत्र दशभेदाः सन्ति नाटकं प्रकरणं भाणः व्यायोगः समवकारः डिमः ईहा मृगः अङ्कः वीथि प्रहसनम् एवं। श्रव्यकाव्यस्य त्रिधा भेदः अस्ति पद्यकाव्यं गद्यकाव्यं चम्पू इति। पद्यकाव्यस्य पुनः सप्तभेदाः मुक्तकं युग्मकं सान्दानतिकं कलापकं कुलकं खण्डकाव्यं महाकाव्यमिति। गद्यकाव्यस्य भेदद्वयं कथा आख्यायिका। तर्हि अत्र काव्यस्य भेदः अस्ति श्रव्यकाव्यं तस्य एकः भेदः अस्ति पद्यकाव्यं तस्य पुनः एकः भेदः अस्ति महाकाव्यम्। अस्माकं विषयः अस्ति रघुवंशमहाकाव्यं तर्हि अत्र अन्तर्भवति महाकाव्ये तस्य अन्तर्भावः अस्ति। इदानीं तर्हि महाकाव्यं नाम किं महाकाव्यस्यापि लक्षणमस्ति तदुच्यते सर्गबन्धो महाकाव्यम्। अत्र यद्यद् अस्ति तत् सर्वं महाकाव्यस्य लक्षणे एव भवति। तत्र अत्र बिन्दुरूपेण अत्र मया उपस्थापितं। मूलं लक्षणं भवति सर्गबन्धो महाकाव्यं नाम तत्र सर्गाः भवेयुः। नायकः कथं भवेत् तत्रैको नायकः सुरः सद्वंशः क्षत्रियो वापि धीरोदात्तगुणान्वितः। नायकः एकः नायकः भवेत् सः सूरः भवति इत्युक्ते कश्चन देवः भवेत् अथवा सद्वंशः क्षत्रियः वा सद्वंशः क्षत्रियः कश्चित् स्यात् सः नायकः भवेत् किञ्च धीरोदात्तगुणान्वितः इति सः भवेत्। न भवति। अनन्तरं रसः रसविषये उच्यते शृङ्गारवीरशान्तानाम् एकोङ्गी रस इष्यते
इत्युक्ते शृङ्गाररसः, वीररसः, शान्तरसः, एषु त्रिषु कश्चन एकः अङ्गीरसः भवेत्, इत्युक्ते प्रधानरसः भवेत्। अन्ये ये रसाः सन्ति ते अङ्गरसरूपेण, इत्युक्ते गौणरूपेण ते अपि भवेयुः। अङ्गानि सर्वेपि रसाः सर्वे नाटकसन्धयः। वृत्तं नाम तत्र उपजीव्यं किं स्यात् तद्वदति। इतिहासोद्भवं वृत्तम् अन्यद्वा सज्जनाश्रयं चत्वारस्तस्य वर्गास्युस्तेष्वेकं च फलं भवेत्। इत्युक्ते यत् उपजीव्यं भवेत् तत् इतिहासोद्भवं स्यात्, कश्चन ऐतिहासिकः विषयः स्यात्, अथवा अन्यद्वा सज्जनाश्रयं, कश्चन सज्जनः अस्ति तस्य विषये सा कथा स्यात्। किञ्च तत्र चत्वारस्तत्र वर्गास्युस्तेष्वेकं च फलं भवेत्। वर्गचतुष्टयमस्ति धर्मः, अर्थः, कामः, मोक्षः। एतेषु चतुर्षु वर्गेषु चत्वारः वर्गाः तत्र स्युः, तेषु एकं फलं तत्र भवेत्। अनन्तरं महाकाव्यस्य मङ्गलाचरणं कीदृशं भवेत् तद्वदति। आदौ नमस्क्रियाशीर्वा वस्तुनिर्देश एव वा क्वचिन्निन्दाखलादीनां सतां च गुणकीर्तनं। मङ्गलाचरणं नमस्क्रियात्मकं भवेत्, अथवा आशीर्वादात्मकं भवेत्, अथवा वस्तुनिर्देशात्मकं भवेत्। क्वचित् निन्दाखलादीनां सतां च गुणकीर्तनं। क्वचित् मङ्गलचरणे खलाम् इत्युक्ते दुर्जनानां निन्दा, सताम् इत्युक्ते सज्जनानां गुणकीर्तनम् एवमपि भवितुम् अर्हति मङ्गलचरणे। छन्दविषये उच्यते एकवृत्तमयैः पद्यैः अवसाने अन्यवृत्तकैः। प्रत्येकं सर्गेषु किञ्चित् एकं छन्दः भवेत्, सर्गान्ते अन्यत् छन्दः भवितुम् अर्हति, एवमत्र उच्यते। अनन्तरं सर्गाः कीदृशाः भवेयुः तद्वदति। नातिस्वल्पाः नातिदीर्घाः सर्गा अष्टाधिका इह नानावृत्तमयः क्वापि सर्गः कश्चन दृश्यते सर्गान्ते भाविसर्गस्य कथायाः सूचनं भवेत्। अत्र दोषः अस्ति, भवेत् इति स्यात्। तर्हि सर्गाः नातिस्वल्पाः, अतिस्वल्पाः न भवेत्, नातिदीर्घाः, अतिदीर्घाः अपि न भवेत्। किञ्च अष्टाधिका इह, न्यूनातिन्यूनम् अष्टाधिका इत्युक्ते नवसर्गाः भवेयुः एव, ततः न्यूनं भवति चेत् महाकाव्यत्वं न भवति। किञ्च नानावृत्तमयः क्वापि सर्गः कश्चन दृश्यते, तत्र वृत्तम् अधिकं भवितुम् अर्हति। पुनः सर्गान्ते भाविसर्गस्य कथायाः सूचनं भवेत्। प्रत्येकं सर्गस्य अन्ते अग्रिमसर्गे का कथा वर्ण्यते तस्य सूचनमपि तत्र स्यात्, एवं सर्गविषये उच्यते। अनन्तरं वर्णनं, तत्र किं किं वर्णयितुं शक्यते, अथवा महाकाव्ये कस्य केषां वर्णनं लभ्यते तदत्र अनेके विषयाः सन्ति। संध्या, सूर्य, इंदु, रजनी, प्रदोष, ध्वांत, वासराः। प्रातः, मध्याह्न, मृगया, शैल, ऋतु, वन, सागराः। संभोग, विप्रलम्भौ च मुनि, स्वर्ग, पुर, अध्वराः। रण, प्रयाण, उपयम, मंत्र, पुत्रोदय आदयः। वर्णनीया यथायोग्यं सांगोपांग अमीयः। एते विषयाः सन्ति, एतेषु यथायोग्यं विषयाः तत्र वर्णनीयाः भवन्ति। किञ्च महाकाव्यस्य नामकरणं कथं भवेत् तद्विषये उच्यते। कवेर्वृत्तस्य वा नाम्ना नायकस्य इतरस्य वा। कवेः नाम्ना महाकाव्यस्य नाम भवितुमर्हति, वृत्तस्य वा नाम्ना, महाकाव्ये यत् वर्ण्यते, यत् उपजीव्यमस्ति तदनुसारं वा महाकाव्यस्य नाम भवितुम् अर्हति, अथवा नायकस्य नाम्ना, काव्ये यः नायकः अस्ति नायकस्य नामानुसारमपि महाकाव्यस्य नामकरणं भवितुम् अर्हति। वर्णनं, हाँ, महाकाव्ये सन्ध्यावर्णनं, सन्ध्या इत्यस्य वर्णनं भवितुमर्हति, नाम सन्ध्याकाले कथं भवति इति वर्णनं। सूर्यस्य वर्णनं कर्तुं शक्यते, नाम तत्र भवति। पुनः इन्दु इत्युक्ते चन्द्रः, चन्द्रस्य वर्णनं। रजनी नाम रात्रिकाल, रात्रिकालस्य वर्णनं। प्रदोषः इत्युक्ते रात्रेः पूर्वभागः, तस्य वर्णनं। ध्वान्त इत्युक्ते अन्धकारः, अन्धकारस्य वर्णनं। वासराः दिनं, तस्य वर्णनं। प्रातः, प्रातःकालस्य वर्णनं। मध्याह्न, मध्याह्नकालस्य वर्णनं। मृगया, मृगगमनं, तस्य वर्णनं। शैल इत्युक्ते पर्वतस्य वर्णनं। ऋतु, ऋतुवर्णनं। वन, वनस्य वर्णनं। सागराः, सागरस्य वर्णनं। पुनः संभोग इत्युक्ते शृङ्गारादि वर्णनं। विप्रलम्भौ इत्युक्ते विच्छेद, यदा नायक नायिकयोः विच्छेदः भवति न विप्रलम्भ, तस्य वर्णनं। च मुनि, स्वर्ग, मुनि, मुनेः वर्णनं, स्वर्गस्य वर्णनं। पुर इत्युक्ते नगरस्य वर्णनं,
अध्वराः स्वर्गस्य वर्णनं, यागस्य वर्णनं, पुनः रण रण इत्युक्ते युद्धस्य वर्णनं, प्रयाण इत्युक्ते गमनं, गमनस्य वर्णनं, उपयम, हाँ प्रयाण उपयम, उपयम इत्युक्ते आगमनं, मंत्र मंत्रस्य वर्णनं, पुत्रोदय पुत्रप्राप्तिः आदयः इत्यादीनां वर्णनं तत्र भवितुमर्हति। तत्र वर्णनीय यथा योग्यं सर्वेषां भवेत् इति नास्ति, यथा योग्यं तथा अवश्यं भवेत्, तेन तस्य महाकाव्यत्वम् आगच्छति। साङ्गोपाङ्ग अमीयः, साङ्गोपाङ्ग नाम अङ्गसहिततया वर्णनं तत्र भवेत्। एवम् अत्र अस्ति अस्माकं यः विषयः अस्ति रघुवंशं, तत्र एतत् लभ्यते नाम पूर्वं यद् यद् लक्षणमुक्तं, यथा सर्गबन्धो भवेत् रघुवंशे अस्ति, नायकः सद्वंशक्षत्रियः श्रीरामचन्द्रः अस्ति, रसः शृङ्गारवीरशान्तिषु कश्चन एकः अङ्गिरसः भवेत्, अत्र वीररसः अस्ति, वृत्तमस्ति इतिहासोद्भवम् अथवा सज्जनाश्रयमपि भवितुमर्हति रामचन्द्रस्य विषये। पुनः मङ्गलचरणमस्ति, नमस्कारात्मकं मङ्गलचरणमस्ति, छन्दः मुख्यतया अनुष्टुप् छन्दः अस्ति, सर्गान्ते प्रहर्षिणी इत्यादि छन्दसां प्रयोगः तत्र दृश्यते। सर्गाः अपि नाति स्वल्पाः सन्ति, नाति दीर्घाः अपि सन्ति, किञ्च अष्टाधिका भवेत्। रघुवंशमहाकाव्ये ऊनविंशतिः सर्गाः सन्ति। पुनः सर्गान्ते भाविसर्गस्य सूचना अपि लभ्यते। अनन्तरं वर्णनायां यद् अस्ति रघुवंशे मृगया वर्णनं लभ्यते। दशरथः यदा मृगां प्रति गच्छति तत्र मृगया वर्णनमस्ति। पुनः ऋतुवर्णनं लभ्यते, तत्र वसंत ऋतोः वर्णनं तत्र अस्ति। किञ्च रणयुद्धस्य वर्णनमपि तत्र लभ्यते। प्रयाणस्य वर्णनमस्ति, वसिष्ठ आश्रमगमनम्, अयोध्यायाः प्रत्यागमनम् इति प्रयाणवर्णनमपि अस्ति। अनन्तरं पुत्रोदयः पुत्रप्राप्तिः भवति दिलीपस्य, तद् वर्णनमस्ति। एवम् एतेषां तत्र वर्णनं लभ्यते। अनन्तरं नामकरणं, नामकरणम् अत्र अस्ति वृत्तस्य नाम्ना। तत्र रघुवंशम् इत्यत्र रघुवंशे ये नृपाः सन्ति तेषां वर्णनमस्ति, अतः वृत्तस्य नाम्ना अत्र काव्यस्य नामकरणं जातम्। इदानीं रघुवंशस्य विषये चर्चायाः प्राक् आदौ अस्य ग्रन्थस्य यः रचयिता अस्ति कालिदासः, तस्य विषये किञ्चित् आलोच्यते। कालिदासस्य देशकालविषये तत्र दृढतरप्रमाणाभावात् निर्दिष्टतया किमपि वक्तुं न शक्यते। तथापि तत्र विदुषां वैमत्यं दृश्यते। केचन वदन्ति काश्मीरः इति तस्य देशः, केचन वदन्ति वङ्गदेशः, केचन वदन्ति मिथिला, केचन वदन्ति मगधः, केचन वदन्ति उज्जयिनी। एवं वैमत्यं तत्र दृश्यते। परन्तु तस्य शिलालेखादि नाना आधारैः, किञ्च कालिदासस्य रचनायां तत्र भौगोलिकस्थितेः या वर्णना लभ्यते, तदनुसारं तस्य देशः उज्जयिनी इति वक्तुं शक्यते। एवञ्च उज्जयिनी इति एव देशः इति बहुभिः स्वीक्रियते। एवमेव कालविषयेपि तत्र बहूनि मतानि दृश्यन्ते। अत्र यथा ख्रीष्टपूर्वप्रथमशताब्दी इति वदति सर् विलियम् जोन्स् महोदयः, वेवर् याकोबी मानियर् ते वदन्ति ख्रीष्टीयप्रथमद्वितीयशतकयोर्मध्ये कालिदासः आसीत्। मैक्डोनल्ड् वदति ख्रीष्टीयपञ्चमशतके आसीत्। हार्नेल् प्रभृतयः वदन्ति ख्रीष्टीयपञ्चमषष्ठशतके आसीत्। आर् कृष्णमाचार्यर् वदति ख्रीष्टीयषष्ठशतके आसीत्। रामावतार शर्मा वदति ख्रीष्टीय 379 to 450 शतकं तस्मिन् मध्ये सः आसीत्। एवञ्च तत्र वैमत्यम् अस्ति, परन्तु अत्रापि तत् शिलालेखादि आधारैः एवं स्थिरीक्रियते यत् ख्रीष्टपूर्वप्रथमशतकात् चतुर्थशतकमध्ये कालिदासः आसीत् इति बहुभिः स्वीक्रियते। इदानीं कालिदासस्य कृतयः। कालिदासस्य सप्तकाव्यरत्नानि प्रथितानि। तेषु महाकाव्यद्वयमस्ति कुमारसम्भवं रघुवंशं, खण्डकाव्यद्वयमस्ति मेघदूतं ऋतुसंहारं, नाटकत्रयमस्ति अभिज्ञानशाकुन्तलं, मालविकाग्निमित्रं, विक्रमोर्वशीयम् इति सप्तकाव्यरत्नानि प्रसिद्धानि। परन्तु कालिदासस्य नाम्ना 40 अधिकाः कृतयः लभ्यन्ते। परन्तु तत्र यः रचयिता कालिदासः अस्ति सः कालिदासः अयमेव कालिदासः इति विषये तत्र प्रमाणं नास्ति। तस्मात् तत्र कालिदासस्य रचना इति न उच्यते, परन्तु अत्र सप्तकाव्यरत्नानि उक्तानि, अत्र प्रसिद्धानि सन्ति। एतत् अत्र प्रसिद्धानि काव्यरत्नानि सन्ति कालिदासस्य। इदानीं रघुवंशस्य परिचयः। रघुवंशम् इति
काव्येषु महाकाव्यं भवति। अत्र ऊनविंशतिः सर्गाः सन्ति। अलङ्कारः अस्ति मुख्यतया अत्र अलङ्कारः अस्ति उपमालङ्कारः, परन्तु तद् अपेक्षया उत्प्रेक्षा यमकालङ्कारः अनुप्रासः एतेषामपि तत्र वर्णनं लभ्यते, परन्तु मुख्यतया उपमालङ्कारस्यैव प्रयोगः बाहुल्येन दृश्यते। छन्दः अस्ति अनुष्टुप् छन्दः, प्रधानछन्दः। अन्येषामपि छन्दसां प्रयोगः तत्र दृश्यते, परन्तु मुख्यं छन्दः अस्ति अनुष्टुप् छन्दः। अत्र रसः अस्ति, मुख्यरसः अस्ति वीररसः। अन्येषां शृङ्गारकरुणादीनामपि अत्र प्रयोगः अस्ति, परन्तु मुख्यरसः अस्ति वीररसः। गुणः भवति प्रसादगुणः। अत्र उपजीव्यं भवति रघुवंशीयनृपाणां वंशवर्णनम्, इत्युक्ते रघुवंशे ये नृपाः आसन् तेषां चरितकथनम् इति अस्ति अस्य रघुवंशमहाकाव्यस्य विषयः। अस्मिन् महाकाव्ये नायकः भवति श्रीरामः। काव्यस्य उत्सः भवति रामायणं पुराणानि। वस्तुतः रामायणे या कथा लभ्यते रामकथा तत्तु लभ्यते, परन्तु अन्ये ये विषयाः सन्ति तत् रामायणे न लभ्यते, परन्तु रघुवंशे अस्ति। तस्य उत्सः भवति पुराणं। तत्र वायुपुराणे अस्ति, ब्रह्मपुराणे अपि अस्ति, एवं पुराणानि अपि अस्य उत्सत्वेन स्वीकर्तुं शक्यते। इदानीं रघुवंशमहाकाव्यस्य बह्व्यः टीकाः सन्ति। तेषु टीकासु प्रसिद्धा टीका भवति सञ्जीविनी इति टीका। टीकाकारः अस्ति मल्लिनाथः। इदानीं रघुवंशस्य विषयः अस्ति रघुवंशे नृपाणां वर्णनं। तर्हि केषां वर्णनमस्ति तदत्र द्रष्टुं शक्यते। आहत्य 29 राज्ञाम् अत्र वर्णनं प्राप्यते रघुवंशमहाकाव्ये। आदौ दिलीपात् आरभ्यते। दिलीपः, रघुः, अजः एवं क्रमेण अत्र द्रष्टुं शक्यते। तत्र दिलीपस्य वर्णनमस्ति आदिमद्वयोः सर्गयोः। अनन्तरं रघुः वर्णनं लभ्यते तृतीये, चतुर्थे, पञ्चमे। अजस्य वर्णनं लभ्यते पञ्चमे, षष्ठे, पञ्चमतः अष्टमपर्यन्तम्। अनन्तरं दशरथस्य वर्णनम् आरभ्यते अष्टमात् दशमपर्यन्तं। ततः परं रामकथा आरभ्यते, श्रीरामचन्द्रस्य चरितं। तद् दशमसर्गात् आरभ्य पञ्चदशसर्गं यावत् चलति। अयमेव भागः मुख्यतया नाम रामायणे यत् लभ्यते सः भागः अत्र कालिदासेन रचितः अस्ति। अनन्तरं कुशस्य चर्चा आरभ्यते 16 सर्गे। ततः परम् अतिथेः चर्चा अस्ति 17 सर्गे। ततः परं निषधात् आरभ्य निषधनल इत्यतः आरभ्य तत् 18 सर्गे तत् लभ्यते। अस्तु, अत्र एकः विषयः वक्तव्यः अस्ति। अत्र सूर्यवंश इति तु प्रसिद्धः अस्ति, श्रीरामचन्द्रः सूर्यवंशः अस्ति। अत्र येषां वर्णनमस्ति अत्र ते सर्वे सूर्यवंशीयाः। तेन सह अत्र सूर्येण सह एतेषामपि साम्यम् अस्ति। तत् कथमिति चेत् सूर्यः यदा प्रातः उदेति तस्य तेजः किञ्चित् मृदु भवति, अनन्तरं शनैः शनैः तेजवृद्धिः भवति। अत्रापि रघुवंशे दिलीपात् यदा आरभ्यते तदा तेषां तेजः वर्धते। नाम यथा रघुः दिग्विजययात्रा भवति, अनन्तरं भोजराजेन सह मैत्री भवति, एवं क्रमेण तेषां वर्धनं भवति। अनन्तरं सूर्यः यदा मध्यगगनम् आरोहति तदा सूर्यस्य तेजः बहु तेजः भवति, प्रखरं भवति। तथैव यदा रामचन्द्रस्य कालः आगच्छति तदा रामस्य शौर्यं, प्रतापः, तेजः तथा सूर्यवत् नाम मध्यगगनारूढः सूर्यवत् भवति। अनन्तरं सूर्यः यदा सायङ्काले अस्तं गच्छति तदा यथा सूर्यस्य तेजः क्षीणं भवति तथैव अन्तिमकाले इत्युक्ते ध्रुवसन्धिः, सुदर्शन, अग्निवर्ण तेषां यदा वर्णनं लभ्यते तदा दृश्यते नाम रघुवंशीयानां यथा तेजः आसीत् तदा तत् नास्ति, तत् नष्टं जातम्। एवं सूर्येण सह अत्र साम्यं द्रष्टुं शक्यते। अस्तु, इदानीं सर्गशः रघुवंशकाव्यस्य किञ्चित् पश्यामः। प्रथमसर्गः अस्ति। अत्र प्रथमसर्गस्य आदौ मङ्गलचरणं क्रियते। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अत्र पार्वती परमेश्वरयोः नमस्काररूपं मङ्गलम् आचरितमस्ति कालिदासेन। मुख्यविषयः अस्ति अस्मिन् सर्गे वसिष्ठाश्रमाभिगमनं। दिलीपः अस्ति, तस्य पत्नी सुदक्षिणा अस्ति। तयोः पुत्रप्राप्तिः न जाता, तस्मात् पुत्रप्राप्तये तौ वसिष्ठस्य आश्रमं गच्छतः तद् वर्णनम् अत्र लभ्यते। अनन्तरं वसिष्ठः वदति यत् स्वर्गधेनुः अस्ति नन्दिनी, तस्याः सेवा करणीया, सा प्रसन्ना भवति चेत् भवतोः पुत्रप्राप्तिः भवति। एवं प्रथमसर्गे अयं विषयः अस्ति। अनन्तरं द्वितीयसर्गे नन्दिन्याः वरदानम् उच्यते। दिलीपः सुदक्षिणा च उभौ अपि मिलित्वा नन्दिन्याः सेवाम् अकुरुताम्। अनन्तरं नन्दिनी प्रसन्ना भूत्वा वरं ददाति
तेन वरेण तेषां नाम सुदक्षिणायाः गर्भधारणं भवति इति द्वितीयसर्गे। तृतीयसर्गे किमस्ति? तृतीयसर्गे दिलीपस्य पुत्रस्य रघोः जन्म भवति। अनन्तरं तस्य यौवराज्याभिषेकः भवति। ततः परम् अत्र इन्द्रेण सह एकः युद्धः अस्ति। तस्मिन् युद्धे रघोः जयः भवति। अनन्तरं दिलीपस्य अश्वमेधयज्ञस्य फलप्राप्तिरपि भवति। ततः दिलीपस्य गमनेन अस्य सर्गस्य समाप्तिः भवति। चतुर्थे सर्गे रघोः दिग्विजयः उच्यते। अत्र दिलीपस्य वानप्रस्थाश्रमगमनं जातम्। इदानीं रघुः अस्ति राजा, तत्र अयोध्यायाः राजा अस्ति रघुः। सः शरत्काले दिग्विजयार्थं सः प्रतिष्ठति। आदौ सः पूर्वस्यां दिशि आगच्छति। पूर्वस्मिन् दिशि आगत्य तत्र जयप्राप्तिः भवति। ततः वङ्गप्रदेशम् आगच्छति। वङ्गप्रदेशं जित्वा उत्कलदेशं गच्छति। ततः कलिङ्गदेशं गच्छति। ततः परं दक्षिणस्यां दिशि सः गच्छति। अनन्तरं दक्षिणस्यां दिशि तत्रापि जयं लब्ध्वा उत्तरदिशि गच्छति। तत्रापि जयं लब्ध्वा पुनः अयोध्यां प्रति आगच्छति। आगत्य च विश्वजित् यागं सः सम्पादयति। अनन्तरं पञ्चमसर्गे रघोः पुत्रस्य अजस्य जन्म भवति। किञ्च अजस्य स्वयंवराभिगमनं तत्र उच्यते। विदर्भराज अस्ति भोजराजः, तस्य भगिनी अस्ति इन्दुमती, तस्याः स्वयंवरसभायां सः गच्छति। तद्वर्णनम् अत्र लभ्यते। अनन्तरं षष्ठसर्गे इन्दुमत्याः स्वयंवरवर्णनम् अस्ति। अत्र एकः श्लोकः अस्ति, सञ्चारिणी दीपशिखेव रात्रौ यं यं व्यतीयाय पतिं वरासा नरेन्द्रमार्गाट्ट इव प्रपेदे विवरणभावं ससभूमिपालः। अत्र नाम स्वयंवरसभायाः वर्णनमस्ति। अत्र नाम काचित् सञ्चारिणी दीपशिखा यदा मार्गे गच्छति तर्हि मार्गयोः उभयपार्श्वे यानि भवनानि तिष्ठन्ति तत्र प्रकाशः भवति। इदानीं सा दीपशिखा यदा अग्रे गच्छति तदा पूर्वत्र किं भवति, भवनयोः तत्र अन्धकारः आगच्छति। तथैव इन्दुमती यस्य समीपं गच्छति, यस्य राज्ञः समीपं गच्छति, तस्य मुखे प्रकाशः दृश्यते। अनन्तरं सः यदा अग्रे गच्छति तस्य मुखे तत् विवरणभावः आगच्छति। एवमत्र उपमया कालिदासः वर्णयति। तस्मात् कालिदासस्य नाम दीपशिखा कालिदासः इति उच्यते। अत्र बहु सम्यक्तया अस्ति। अनन्तरं सप्तमसर्गे तयोः विवाहः जायते। अष्टमे सर्गे अजविलापः अस्ति। नाम अत्र इन्दुमत्याः मरणं जायते, तेन दुःखेन अजः विलापं करोति, तद्वर्णनम् अत्र लभ्यते। अनन्तरं नवमे सर्गे दशरथस्य कथा आगच्छति। अजस्य पुत्रः दशरथः, सः इदानीं राजा जातः। सः मृगार्थं वनं गच्छति। तत्र श्रवणकुमारः इति अन्धमुनिपुत्रः आसीत्। सः जलं पिबति। दशरथः तत् भ्रमवशात् तत्र शब्दवेधी बाणप्रहारं कृतवान्। तेन तस्य मृत्युः जातः। अनन्तरं ततः परम् अन्धमुनिः नाम श्रवणकुमारस्य यः पिता अस्ति सः दशरथाय शापं ददाति यत् भवतः अपि एवं पुत्रशखेन मृत्युः भवेत् इति शापदानं तत्र लभ्यते। अनन्तरं दशमसर्गात् रामकथा आरभ्यते। मुख्यतया रामायणे या कथा अस्ति सा कथा दशमसर्गात् पञ्चदशसर्गपर्यन्तम् अस्ति। तत् अत्र न उच्यते, अग्रे गच्छामः। अनन्तरं षोडशे आगत्य रामस्य पुत्रः कुशः राजा भवति। कुशस्य राज्यशासनं तत्र उच्यते। तस्मिन् सर्गे मुख्यविषयः अस्ति कुमुद्वती परिणयः। कुमुद्वती अस्ति नागराजस्य कन्या कुमुद्वती। कुमुद्वत्या सह कुशस्य परिणयः भवति। सा कथा अत्र वर्ण्यते। अनन्तरं सप्तदशे सर्गे अतिथेः वर्णनं। कुशस्य पुत्रः अतिथिः, सः राजा भवति। अतिथिः दुर्जयनाम्ना राक्षसा सह युद्धम् अकरोत्। तस्मिन् युद्धे तस्य प्राणनाशः भवति। अनन्तरम् अष्टादशे सर्गे वंशानुक्रमः लभ्यते। नाम अतिथेः परं के राजानः आसन् केवलं नाममात्रं तत्र उच्यते। तेषां कीर्तयः अथवा तेषां कापि कथा इत्यादिकं किमपि तत्र न लभ्यते, केवलं नाममात्रमस्ति। अत्र नामानि द्रष्टुं शक्यते। अनन्तरं ध्रुवसन्धिः आसीत्। ततः परम् आसीत् सुदर्शनः। सुदर्शनः यदा षड्वर्ष आसीत् तस्य वयः, तस्मिन्नेव वयसि सः राजा अभवत्। यतोहि तस्य पितुः ध्रुवसन्धेः मृत्युः जाता। ततः परं सुदर्शनः षड्वर्षदेशीयः सः राजा अभवत्। अयं सर्गः अस्ति सर्वन्यूनश्लोकः अस्मिन् सर्गे दृश्यते। अनन्तरम् अन्तिमसर्गः अस्ति। अत्र अस्ति अग्निवर्णशृङ्गारः। रघुवंशस्य अन्तिमः यः राजा अस्ति अग्निवर्णः, सुदर्शनस्य पुत्रः,
सः राजा जातः, परन्तु सः आसीत् भोगविलासी। तस्य राज्यकर्मणि मनः नासीत्। सः मन्त्रिषु राज्यभारं समर्प्य भोगव्यसनासक्तः आसीत्। अनन्तरं तेन भोगेन एव तस्य मृत्युः जायते। तस्य मृत्योः अनन्तरम् अग्निवर्णस्य या प्रधाना महिषी आसीत्, सा तत्र अयोध्यायाः राज्यभारं तस्यै मन्त्रिणः तस्यै अर्पितवन्तः। एवं क्रमेण अत्र रघुवंशस्य कथा अत्रैव समाप्यते। आहत्य रघुवंशस्य श्लोकसङ्ख्या अस्ति, अत्र द्रष्टुं शक्यते 1569 इति अस्ति। एवं अत्र समाप्यते। अत्र काश्चन सूक्तयः सङ्कलिताः सन्ति रघुवंशस्थाः। यथा हेम्न संलक्ष्यते ह्यग्नौ विशुद्धिश्यामिकापि वा इति प्रथमसर्गे लभ्यते। हेम्न इत्युक्ते सुवर्णः, तस्य विशुद्धिः अथवा श्यामिका इत्युक्ते दोषः कुत्र दृश्यते? अग्नौ दृश्यते, अग्नौ द्रष्टुं शक्यते। अनन्तरमस्ति त्याज्यो दुष्टः प्रियोप्यासीत् अङ्गुलीवोरगक्षता। उरगः इत्युक्ते सर्पः। सर्पेण दष्टा अङ्गुली यथा अस्माकं प्रिया भवति चेदपि त्याज्या भवति, तथैव प्रियः कश्चन दुष्टः भवति चेत् सः त्याज्यः भवति इति अत्र वदति। अनन्तरं प्रतिबध्नाति हि श्रेयः पूज्यपूजा व्यतिक्रमः। यः पूज्य अस्ति तस्य पूजा न क्रियते चेत् श्रेयः प्रतिबध्नाति। एवं प्रथमसर्गे त्रयमस्ति। अनन्तरं शस्त्रेण रक्ष्यं यद् अशक्य रक्ष्यं न तद् यशश्शस्त्रभृतां क्षिणोति। अत्र समयाभावात् एतत् न लभ्यते, केवलम् अहं पठित्वा गच्छामि। सम्बन्धम् आभाषणपूर्वम् आहुः, पदं हि सर्वत्र गुणैर्निधीयते। प्रणिपातप्रतीकारः संरम्भो हि महात्मनाम्। उष्णत्वम् अग्न्यातपसंप्रयोगात् शैत्यं हि यत्सा प्रकृतिर्जलस्य। अनन्तरमस्ति नक्षत्रताराग्रहसङ्कुलापि ज्योतिष्मति चन्द्रमसैव रात्रिः, भिन्नरुचिर्हि लोकः। अनन्तरमस्ति मरणं प्रकृतिशरीरिणां विकृतिर्जीवितम् उच्यते बुधैः। तेजसां हि न वयः समीक्ष्यते, यशोधनानां हि यशो गरीयः। आज्ञा गुरूणां ह्यविचारणीया, प्रागेव मुक्ता नयनाभिरामाः। प्राप्येन्द्रनीलं किमुतोन्मयूखं, तुल्यपुष्पाभरणो हि धीरः। प्रह्वेष्वनिर्बन्धरुषो हि सन्तः, अम्बुगर्भो हि जीमूतश्चातकैरभिनन्द्यते। प्रवृद्धौ हीयते चन्द्रः समुद्रोऽपि तथाविधः। स्वादुभिस्तु विषयैस्ततो दुःखम् इन्द्रियगणो निवार्यते। एवमत्र सूक्तयः तत्र लभ्यन्ते। इत्युक्त्वा सर्वेभ्यः यथायोग्यं प्रणामादिकं विनिवेद्य अत्रैव समाप्यते। सर्वेभ्यः नमो नमः।